विष्णवेदं नमः ॐ तैयज्ञं बर्हिषे प्रोक्षन्न पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषे स्तुते स्वाहा इदं विष्णवेदं नमः ॐ तस्मात् यज्ञात् सर्वभूताः समृतं ऋषिराज्यं पशुगस्तागश्चक्रेवा यव्यान् आरण्यान् ग्राम्याश्चिते इदं विश्ववेदं नमः ॐ तस्मात् यज्ञात् सर्वभूताः समृतं ऋषिराज्यं पशुन् ग्राम्याश्चिते स्वाहा इदं विश्ववेदं नमः ॐ तस्मात् यज्ञात् सर्वभूताः समृतं ऋषिराज्यं पशुगस्तागश्चक्रे वा यव्यान् आरण्यान् ग्राम्याश्चिते स्वाहा इदं विश्ववेदं नमः ॐ तस्मात् यज्ञात् सर्वभूताः पृचः सामान् जग्गिरे छन्दागंसि जग्गिरे तस्मात् यजुस्तस्मात् जायता स्वाहा इदं विश्ववेदं नमः।